खलु परसवर्णः क्रियते तूग्लि इति सूत्रेण। तर्हि अस्माभिः दृष्टमासीत् तकारस्य परसवर्णः भवति लकारे परे। एवं तवर्गस्य तकारस्य केवलं नहीं तवर्गस्य लकारे परे परसवर्णः भवति इति तोर्लि इति सूत्रेण ज्ञाप्यते। अस्तु अद्य अन्ते चर्चयामः तं विषयं यः प्रश्नः पृष्टः आसीत्। अस्तु पुनः अद्य अग्रे चलामः। अस्माकम् अग्रिमं सूत्रमस्ति स्तम्भोः पूर्वस्य। किमस्ति? उदः स्तम्भोः पूर्वस्य। उदः स्तम्भोः पूर्वस्य। अत्र पदत्रयम् एवं सामान्येन दृश्यते। अस्तु उदयः इति पञ्चम्यन्तं पदं वर्तते। पुनश्च स्थास्तम्भोः इति षष्ठ्यन्तं पदमस्ति। पुनश्च पूर्वस्य इत्यपि षष्ठ्यन्तं पदमस्ति। अत्र पदत्रयं सामान्येन सूत्रे विद्यते। अस्मिन् सूत्रे पश्यन्तु बहूनां सूत्राणां सहकारः भविष्यति, पुनः अस्य अर्थनिष्पत्तिः भविष्यति। पुनश्च अस्य यद् उदाहरणम् अस्ति तत्रापि अन्येषामपि सूत्राणां सहकारः द्रक्ष्यते अस्माभिः। अतः किञ्चित् तस्य सम्बन्धः अस्माभिः धैर्येण अवलोकनीयः। अस्तु तर्हि उदः इति पञ्चम्यन्तं पदं वर्तते। पुनः प्रकाशः आगच्छति वा? अस्तु तर्हि पूर्वव्यवस्थां कुर्मः। स्तम्भोः इति षष्ठ्यन्तं पदमस्ति। अस्तु पुनश्च स्तम्भो इति द्विवचनान्तं रूपम् अस्ति। अस्ति पुनः स्तम्भ अस्ति, अतः द्विवचनान्तम् इदं। पुनः पूर्वस्य इति षष्ठी एकवचनान्तं। पुनः अत्र एकं सूत्रं भवति अनुस्वारस्य यै परसवर्णः। अनुस्वारस्य यै परसवर्णः इति सूत्रम् अस्ति। अस्तु ततः परसवर्णः इत्यतः सवर्णस्य अनुवृत्तिः आगच्छति। किं सूत्रमस्ति? अनुस्वारस्य यै परसवर्णः। इतः केवलं सवर्णः इत्यस्य अनुवृत्तिः अत्र आगच्छति। अस्तु केवलम् एतत् सूत्रस्य इदानीं प्रयोजनं नास्ति, केवलम् इतः अस्माभिः अनुवृत्तिः द्रष्टव्या। सवर्णः इति पदस्य अनुवृत्तिः आगच्छति। यद्यपि अत्र परसवर्णः इति समस्तं पदमस्ति, तथापि अत्र एवं उच्यते यत् सवर्णपदे एव स्वरितत्वप्रतिज्ञा कृता अस्ति। अतः सवर्ण शब्दस्यैव पुनः उत्तरत्र सम्बन्धः, इत्युक्ते अस्यैव अनुवृत्तिः भवति, न तु पर इत्यस्य। अस्तु एवं सामान्येन समस्तं पदमिदम्, अतः परसवर्णः इति सम्पूर्णस्य अनुवृत्तिः भवेत्। किन्तु सवर्ण इति पदे एव स्वरितत्वप्रतिज्ञा अस्ति, अतः अस्यैव अनुवृत्तिः भवति। अस्तु यत्र यस्य अनुवृत्तिः अस्ति तत्र एवं स्वीक्रियते यत् अत्र स्वरितत्वप्रतिज्ञा वर्तते। अस्तु यत्र यत्र स्वरितत्वप्रतिज्ञा तस्यैव सूत्रं विहाय अन्यत्र सम्बन्धः भवितुम् अर्हति। अतः सवर्णः इति एकदेशे अयं किमस्ति? परसवर्णः इति सम्पूर्णं पदमस्ति, तथापि अस्य एकदेशः इत्युक्ते एकः अंशः, एकदेशः अथवा एकः अंशः भवति सवर्णः इति पदम्। अत्रैव केवलं स्वरितत्वप्रतिज्ञा अस्ति इत्येतस्मात् कारणात् सवर्णः इति पदं केवलम् अत्र सम्बध्यते। कुत्र? उदः स्तम्भोः पूर्वस्य इति सूत्रे। अस्तु तर्हि सवर्णः इति पदम् इतः आगच्छति। एतदिदानीं मार्जयामि, अनेन प्रयोजनं नास्ति। अतः सवर्णः इति पदम् अनुवर्तते। पुनः अयं सवर्णः इति पदं पूर्वस्य इत्यनेन सह सम्बध्यते। पूर्वस्य इत्यनेन सह अस्य सम्बन्धः भवति। तर्हि पूर्वस्य सवर्णः
अत्र समासं कुर्मः चेत् पूर्वसवर्णः इति लेखितुं शक्यते खलु? लेखितुं शक्यते। अतः पूर्वसवर्णः पूर्वसवर्ण इति प्रथमान्तं पदमस्ति। अतः कस्य बोधकः भवति अयम्? आदेशस्य बोधकः। अतः पूर्वसवर्णः आदेशः भवति। अत्र कस्मिन् सूत्रे? केन सूत्रेण? आम्, उदरस्थस्तम्भोः पूर्वस्य इति सूत्रेण पूर्वसवर्णः आदेशः क्रियते। किन्तु कस्य स्थाने क्रियते, कदा च क्रियते इति द्रष्टुम् अस्माकं पार्श्वे पदद्वयम् अस्ति। इदानीम् उदः अस्ति, पुनः स्थास्तम्भोः अस्ति। अस्तु, अत्र उदः इत्यत्र पञ्चम्यन्तं पदमस्ति इति वयं जानीमः। पञ्चम्यन्तं पदं दृष्ट्वा का परिभाषा आगच्छति? बहुधा अस्माभिः आम्, तस्माद् इत्युत्तरस्य इति परिभाषा आगच्छति खलु। किन्तु इदानीं तस्य व्याख्यां पश्यामः, का आवश्यकता भवति तस्याः परिभाषायाः, पुनश्च कथं तस्याः प्रवृत्तिः। यतोहि उदस्थस्तम्भोः पूर्वस्य इति सूत्रे एव प्रवृत्तिं कारयितुं परिभाषाम् एनाम् अत्र उल्लिखन्ति आचार्याः। अतः अत्र विविक्तार्थम् अपि वयम् अद्य द्रक्ष्यामः। अस्तु, तर्हि उदः इति पञ्चम्यन्तं पदं वर्तते। अत्र सामान्येन अस्माभिः पूर्वमपि एतत् चर्चितं। प्रायः दिग्योगलक्षणा पञ्चमी भवति एका। दिक् शब्दस्य योगे इत्युक्ते दिशावाचकस्य शब्दस्य योगे पञ्चम्यन्तस्य प्रयोगः क्रियते। पञ्चमी विभक्तेः विधानमस्ति शास्त्रे। अतः उदः इत्यत्रापि दिग्योगलक्षणा पञ्चमी अस्ति। दिग्योगलक्षणा पञ्चमी एव इत्युक्ते दिशावाचक शब्दस्य योगे पञ्चमी विभक्तेः यद् विधानमस्ति, यत्र दिशावाचक शब्दस्य योगे पञ्चमी विभक्तिः भवति, सा पञ्चमी उच्यते दिग्योगलक्षणा पञ्चमी। इत्युक्ते यस्य लक्षणं कारणं दिशावाचकः शब्दः अस्ति, तादृशी पञ्चमी विभक्तिः दिग्योगलक्षणा पञ्चमी। अतः अत्रापि उदः इत्यत्र दिग्योगलक्षणा पञ्चमी अस्ति। अस्तु, तर्हि शब्दस्य पुनः द्विविधा एव दिक्द्वयम् एव सम्भवति। किं भवितुम् अर्हति? पश्यन्तु, अत्र शब्दः अस्ति। शब्दः अस्ति, अत्र कश्चनापि शब्दः अस्ति। अस्य दिशाद्वयम् भवितुम् अर्हति। पूर्वत्वं परत्वं वा? सत्यं खलु? सम्यक्। अतः अत्र दिग्योगलक्षणा पञ्चमी अस्ति उदः इत्यत्र। तर्हि उदः पूर्वस्य भवितुम् अर्हति, परस्य वा भवितुम् अर्हति? भवितुम् अर्हति खलु। तर्हि द्विधा स्थितिः अत्र भवति। पुनश्च स्थास्तम्भोः इत्यत्र षष्ठी विभक्तिः अस्ति। अतः अनयोः स्थाने आदेशः करणीयः। अनयोः स्थाने आदेशः करणीयः। अस्तु, स्थाने इति आयाति खलु अत्र। पुनश्च स्थास्तम्भोः इत्यस्य स्थाने आदेशः करणीयः। पुनः उदः इति पञ्चमी अस्ति। उदः परस्य स्थास्तम्भोः आदेशः भवतु, अथवा उदः पूर्वस्य स्थास्तम्भोः आदेशः भवतु इति इदानीं नियमः नास्ति। यतोहि दिशा तु द्विविधा भवितुम् अर्हति खलु शब्दस्य। पूर्वत्वेन अपि भवितुम् अर्हति, परत्वेनापि भवितुम् अर्हति। अतः उदः पूर्वस्यापि स्थास्तम्भोः आदेशः प्राप्तः अत्र, पुनश्च उदः परस्यापि स्थास्तम्भोः आदेशः प्राप्तः। इदानीं निश्चयः नास्ति यत् उदः पूर्वस्य स्थास्तम्भोः आदेशः करणीयः अथवा उदः परस्य स्थास्तम्भोः आदेशः करणीयः। पुनश्च एकः इतोपि संशयः भवति यत् उदः इत्यनेन अव्यवहितः स्थास्तम्भः अपेक्षितः अथवा व्यवहितः अपि चलिष्यति। इत्येवं प्रकारेण अनियमस्य स्थितिः उत्पद्यते। यदा अनियमः भवति तदा कीदृशं सूत्रम् आगच्छति?
नियमनं कर्तुं परिभाषासूत्रम् आगच्छति। अस्तु, तर्हि अत्रापि परिभाषासूत्रम् आगच्छति। का परिभाषा आगच्छति? तस्मिन् इति निर्दिष्टे पूर्वस्य, तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा आगच्छति। एतच्च वदति उदः परस्य अव्यवहितपरस्य च, इत्युक्ते उदः परः एव उदः शब्दात् परे एव भवतु, पुनः अव्यवहितः भवतु इति नियमनं करोति। अस्तु, तर्हि उदः इत्यस्य अर्थः आगच्छति उदः उदः अव्यवहितपरस्य, अव्यवहितपरयोः एवं लेखितुं शक्यते। अव्यवहितपरस्य वा लिखन्तु, केवलम् अव्यवहितपरस्य, उदः अव्यवहितपरस्य। एषः अर्थः कुतः आगतः? का परिभाषा आगता? वदन्तु। आम्, तस्माद् इत्युत्तरस्य। इदानीम् अस्य अर्थं द्रक्ष्यामः वयं, कथम् एषः अर्थः आगच्छति। अस्तु, तर्हि उदः अव्यवहितपरस्य पुनः स्थास्तम्भोः अस्ति, अतः स्थास्तम्भोः स्थाने पूर्वसवर्णः आदेशः भवति इति सूत्रार्थः आगच्छति। अस्तु, उदः अव्यवहितपरस्य अथवा उदः अव्यवहितपरयोः वचनेन प्रयोगं कुर्मः चेत् उदशब्दात् व्यवहितपरयोः एवं लेखितुं शक्यते। उदशब्दात् व्यवहितपरयोः स्थास्तम्भोः स्थाने पूर्वसवर्णः आदेशः भवति। अस्तु, अयम् अर्थः फलति। स्पष्टं खलु? स्पष्टमस्ति? पश्यन्तु, एवं लेखितुं शक्यते। पुनः अत्र किं दत्तं पश्यामः। अत्र यदि ग्रन्थं पश्यामः चेत् उदः स्थास्तम्भोः पूर्वस्य इति लिखितं। पुनः लिखन्ति उदः परयोः। अत्र अव्यवहितांशः त्यक्तः अस्ति, किन्तु अयम् अवगन्तव्यः। अस्तु, उदः परयोः, परस्य अस्ति, परयोः द्विवचने प्रयोगः कृतः। अस्तु, तर्हि परयोः इति, परयोः पुनः स्थास्तम्भोः, स्थास्तम्भोः अस्त्येव, पुनः स्थाने इत्यंशः त्यक्तः, किन्तु अयम् अवगन्तव्यः। स्थास्तम्भोः पूर्वसवर्णः, पूर्वसवर्णः आदेशः अस्ति, अतः आदेशः अवगन्तव्यः। तर्हि एतस्य अर्थं स्पष्टतया वयं लेखितुं शक्नुमः। उदशब्दात् व्यवहित, उदशब्दात् व्यवहित शब्द पुनः अव्यवहित कुर्मः। अव्यवहित शब्दस्य अर्थः स्पष्टः खलु? आम्, व्यवधानरहित इत्युक्ते मध्ये कश्चन अवरोधः मा भवतु, इत्युक्ते मध्ये कश्चन विजातीयः न भवतु। अस्तु, उदः इत्येतदनन्तरं साक्षात् एव यदा स्थास्तम्भः भवति तदा अव्यवहितः इत्युच्यते। अस्तु, अव्यवहितपरयोः, परयोः, एषः अर्थः तु उदः इत्यस्य तस्माद् इत्युत्तरस्य इति परिभाषा सहकारेण। पुनस्य स्थास्तम्भोः स्थाने, स्थास्तम्भोः स्थाने कः आदेशः भवति? स्थाने पूर्वसवर्णः आदेशः, अतः पूर्वसवर्णः आदेशः। अस्तु, अयम् अंशः सम्पूर्णः अत्र आगच्छति। सम्यक् खलु? तर्हि उदशब्दाव्यवहितपरयोः स्थास्तम्भोः स्थाने पूर्वसवर्णः आदेशः भवति। अयम् अर्थः आगतः। इदानीं पश्यन्तु, अस्माकं पार्श्वे का परिस्थितिः अस्ति। अत्र उद शब्दः अपेक्षितः, उद, पुनः अत्र स्था
अथवा स्तंभ शब्दस्य रूपम् अपेक्षितम्। अस्तु, तर्हि स्तंभ इत्यस्य स्थाने पूर्वसवर्णः भवति। एतावता इदानीम् आगतं खलु? अस्तु, एतावत् स्पष्टं खलु? इदानीम् अस्य उदः इत्यंशस्य विचारः कृतः। इदानीं स्था स्तम्भोः इत्यत्रापि षष्ठी विभक्तिः वर्तते। षष्ठी अस्ति खलु? एतत् मार्जयामि, स्पष्टमस्ति? अस्तु, तर्हि स्था स्तम्भोः इत्यत्र षष्ठी विभक्तिः अस्ति। अतः षष्ठीं दृष्ट्वा का परिभाषा उपतिष्ठते? षष्ठी स्थाने योग एतत्तु उपतिष्ठते, किन्तु षष्ठ्यन्तेन यदि स्थानिनः निर्देशः भवति तर्हि तस्य स्थाने यः आदेशः स कस्य भवति? सामान्येन यथा अस्माभिः एतत् स्मरन्ति वा? संयोगान्तस्य लोपः इत्यत्र संयोगान्तस्य लोपः स्मर्यते। अतः षष्ठ्यन्तेन निर्दिष्टं यद् भवति तस्य स्थाने यः आदेशः भवति। पश्यन्तु, इदानीं यदि वयं वदामः स्था स्तम्भोः स्थाने, तर्हि स्था इति सम्पूर्णस्यापि प्राप्नोति, स्तम्भ इति सम्पूर्णस्य स्थाने पूर्वसवर्णः प्राप्नोति खलु? तर्हि अत्र का परिभाषा आगच्छति? सामान्येन काचित् परिभाषा अस्ति वा? षष्ठ्यन्तस्य अलोन्त्यस्य। अस्तु, सा किं वदति? षष्ठी निर्दिष्टस्य स्थाने यः आदेशः, अस्माभिः अस्य अर्थः दृष्टः आसीत् खलु? तर्हि अत्र अलोन्त्यस्य इति परिभाषा आगच्छति। अलोन्त्यस्य इति परिभाषा आगच्छति, वदति षष्ठी निर्दिष्टस्य स्थाने यः आदेशः षष्ठी निर्दिष्टस्य स्थाने यः आदेशः स अन्त्यस्य अलः भवति। अस्तु, एवं एष एव अर्थः भवति खलु अलोन्त्यस्य? तर्हि षष्ठी निर्दिष्टः अत्र किं पदमस्ति? षष्ठी निर्दिष्टं वदन्तु। स्था स्तम्भोः इति षष्ठ्यन्तेन अस्य निर्देशः अस्ति। अतः षष्ठी निर्दिष्टस्य, तर्हि षष्ठी निर्दिष्टः का? स्था च पुनः स्तम्भ। स्था अस्ति पुनः स्तम्भ अस्ति, एतत् षष्ठ्यन्तेन पदेन निर्दिष्टः। पुनः षष्ठी निर्दिष्टस्य स्थाने यः पूर्वसवर्णः आदेशः स अन्त्यस्य अलः भवति इति अलोन्त्यस्य इति परिभाषा वदति। अतः भ इत्यत्र अन्त्य अल कः भवति? स्तम्भ इति पूर्णम् अस्ति। अतः अत्र अन्तिम अल भवति अकारः, अत्र च आकारः। अतः अनयोः स्थाने परसवर्णः प्राप्तः। किन्तु अत्र अलोन्त्यस्य इत्यस्य अपवादभूता एका परिभाषा उपतिष्ठते। सा च परिभाषा अस्ति आदेहपरस्य इति। आदेहपरस्य इति का परिभाषा अस्ति? एतत् सर्वं यद् सूत्रम् उद्यमानम् अस्ति तत् सर्वम् इदानीम् आयास्यति। एतस्य विविक्तार्थं द्रक्ष्यामः, किन्तु अस्य अर्थस्पष्टता भवतु, एतदर्थं सामान्येन इदानीं चर्च्यते। आदेहपरस्य इयं परिभाषा वदति यत् परस्य यत् विहितम् इत्युक्ते परस्य यत् कार्यम् उक्तम्। इदानीम् उदः परस्य कार्यम् उक्तं खलु? उद शब्दात् व्यवहित परस्य स्था स्तम्भोः पूर्वसवर्णादेशः इति अस्माभिः अर्थः दृष्टः। अतः उदः परस्य कार्यम् उक्तम्। तर्हि परस्य यत् कार्यम् उच्यते तत् अन्त्यस्य न भवति इति अयं वदति, अपि तु आदेः भवति। तत् तस्य अन्त्य अवस्थाने न भवति, अपि तु आदेः भवति। स्पष्टं खलु? आदेः परस्य आं वदन्तु। आदेः परस्य इत्यस्य अस्ति प्रथमाध्यायस्य प्रथमपादस्य 45 चतुःपञ्चाशत्तमं सूत्रमस्ति।
संख्यया इदानीं किमिति अनेकालीयः आदेशः। अनेकाल्शित् सर्वस्य किं वदति? अनेकालीयः आदेशः, पुनश्चित् यः आदेशः। तत्र अस्माभिः दृष्टमासीत् अलुन्त्यस्य इत्यस्य बाधनाय अनेकाल्शित् सर्वस्य पुनश्च ङिच्च इति आगतमासीत्। अस्तु, ङिच्च इति द्वयमपि आगतमासीत् आदेशस्य नियामकं, किन्तु अत्र आदेः परस्य इति परिभाषा उपतिष्ठते। आदेशस्य निश्चयं न करोति, किन्तु सामान्येन वदति परस्य यत् कार्यं विहितं तत् तस्य आदेः भवति। अतः अत्रापि उदः परस्य स्था स्तम्भोः कार्यम् उक्तम्, अतः तस्य अन्त्यस्य अलः न भविष्यति। यद्यपि षष्ठी निर्दिष्टः अस्ति, षष्ठ्यन्तेन निर्दिष्टस्य स्थाने यः आदेशः भवति स अन्त्यस्य अलः अलुन्त्यस्य इत्यनेन प्राप्तः, किन्तु अस्यापि बाधिका परिभाषा आगच्छति आदेः परस्य इति। अनेन उच्यते परस्य यत् किमपि कार्यं विहितं तत्र षष्ठ्यन्तेन निर्देशः यदि कृतः तदापि तत् तस्य आदेः एव भविष्यति, न तु अन्त्यस्य। एवं प्रकारेण अलुन्त्यस्य इत्यस्य अपवादभूता आदेः परस्य इति परिभाषा भवति। अस्तु, तर्हि अनया परिभाषया उच्यते यत् परस्य यद् विहितम् इत्युक्ते स्था स्तम्भोः इत्यनयोः पूर्वसवर्णः उक्तः। परस्य इत्युक्ते उदः परस्य, स्था इत्यस्य परसवर्णः उक्तः, अतः अयं परसवर्णः स्था इत्यस्य आदेः भविष्यति। अतः परसवर्णः कस्य भविष्यति? आदिवर्णः अत्र कः? वदन्तु। सकारः। यतोहि स्था इत्यत्र कः वर्णः अस्ति? पश्यन्तु, स अस्ति, पुनः थ अस्ति। वर्णविन्यासः सम्यक् करणीयः, सन्धिकार्यं करणात् प्राक्। वर्णविन्यासं सम्यक् कुर्मः चेत् कदापि अशुद्धं न भवति। तर्हि उद इत्येतदनन्तरं स्था अस्ति, परस्य च कार्यं विहितम् अत्र, अतः परस्य यद् विहितं, यत् कार्यं विहितं पूर्वसवर्णरूपं कार्यं तत् तस्य इत्युक्ते यस्य विहितं। स्था इत्यस्य इत्युक्ते स्था इत्यस्य पूर्वसवर्णः उक्तः खलु, अतः अयं पूर्वसवर्णः स्था इत्यस्य आदेः भविष्यति, अतः सकारस्य पूर्वसवर्णः भविष्यति। सम्यक् खलु? तथैव स्तम्भ इत्यत्र आदिवर्णः कः? स्तम्भ सकारः, तदनन्तरं च तकारः, अकारः इत्यादिकम् अस्ति। म, भ, पुनः अकारः, एवं वर्णविन्यासः अस्ति अस्य। तर्हि आदिवर्णः सकारः। तर्हि उदः परस्य, स्था इत्यस्य सकारस्य, पुनः स्तम्भ इत्यस्य सकारस्य च पूर्वसवर्णः भवति इति स्पष्टतया अस्य अर्थः आगच्छति। तर्हि एवं वक्तुं शक्यते उद शब्दात् व्यवहित परस्य स्था स्तम्भोः आदेः सकारस्य स्थाने पूर्वसवर्णः आदेशः भवति इति अस्य स्पष्टार्थः वर्तते सूत्रस्य। अस्तु, स्पष्टं खलु? तर्हि उद शब्दात् व्यवहित पूर्वस्य, इदानीं एतस्य उदाहरणं पश्यामः, पुनः सूत्राणि वयम् अनन्तरं द्रक्ष्यामः। अस्तु, इतः परं तस्माद् इत्युत्तरस्य इति सूत्रम् अस्ति, तस्य पदच्छेदं पदार्थं च वयं द्रक्ष्यामः। पुनः आदेः परस्य इत्यपि अस्ति, तस्यापि पदच्छेदः पदार्थः च द्रक्ष्यते, पुनः अर्थविचारः तत्रापि करिष्यते। इदानीम् अस्य अर्थकरणे एतावान् स्पष्टता अर्थस्य जाता। इदानीम् अस्य उदाहरणं पश्यामः, तेन इतोपि स्पष्टता भविष्यति। तर्हि एतद् अस्माभिः ज्ञातं खलु, स्था इत्यस्य सकारस्य पुनः स्तम्भ इत्यस्य सकारस्य च पूर्वसवर्णः प्राप्तः। अस्तु, इदानीम् उदाहरणम् अस्ति उद उपसर्गपूर्वकात्। उद अस्ति, पुनः स्थानम् अस्ति। स्था धातोः ल्युट् प्रत्यये कृते सति स्थानम् इति रूपं भवति। अस्तु,
अस्ति पुनः स्थानम् अस्ति। स्थानम् अस्तु। पुनः स्तम्भधातोः भवति लिट् कृते सति। अस्तु तर्हि उद अस्ति पुनः स्तम्भनम् अस्ति। अस्तु उद इत्येतदनन्तरम् इदानीं पश्यन्तु उद शब्दात् व्यवहितपरत्वम् अस्ति खलु स्था इत्यत्र। अयं स्थानं स्था इत्यस्यैव अस्ति खलु रूपं। स्था धातोः लिट् प्रत्यये कृते सति स्थानम् इति रूपं निष्पन्नं। तर्हि स्था धातोः एव रूपम् अस्ति स्था इत्यस्यैव। अत्र स्था वर्तते। पुनः स्तम्भनम् इत्यत्र स्तम्भ अस्ति। अस्ति खलु अस्ति। तर्हि अत्र कस्य सूत्रस्य विषयः आगच्छति। आम् उदः स्था स्तम्भोः पूर्वस्य अस्य सूत्रस्य अत्र विषयः आगच्छति। अनेन किम् उच्यते उदशब्दात् व्यवहितपरत्वविशिष्टस्य इत्युक्ते उदशब्दात् व्यवहितपरः यदा स्था अस्ति तर्हि अव्यवहितः अस्ति। अत्र मध्यव्यवधानं नास्ति। अतः स्थानं स्था इत्यस्य पूर्वसवर्णः भवति। इदानीं च अयं पूर्वसवर्णः सकारस्य भवति इति अस्माभिः विचारितः खलु। अयं पूर्वसवर्णः स्था इत्यस्य सकारस्य भवति। अत्रापि पूर्वसवर्णः सकारस्य भवति। सवर्णः इत्युक्ते दकारस्य सवर्णः आदेशः भवति। अस्माभिः यः परसवर्णः दृष्टः खलु तोर्लि इत्यत्र, तथैव अत्र इदानीं पूर्वसवर्णस्य विचारः करणीयः। तर्हि पूर्वस्य यः सवर्णः अस्ति सः ज्ञेयः पूर्वम्। पुनश्च एषु सवर्णेषु मध्ये अनेन सकारेण सह यस्य साम्यं स च आदेशः अत्र करणीयः। तर्हि इदानीं दकारस्य सवर्णाः द्रष्टव्याः। सवर्णसंज्ञा केन क्रियते। आम् उच्चैः आम् तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन। तर्हि आस्यम् इत्युक्ते उच्चारणस्थानं च पुनः प्रयत्नश्च यस्य येन तुल्यं भवति तन्मिथः इत्युक्ते तयोः परस्परं सवर्णसंज्ञा भवति इति अस्माभिः दृष्टमासीत्। अतः दकारस्य सह सवर्णः पूर्वं दकारस्य उच्चारणस्थानं द्रष्टव्यम्। दकारस्य उच्चारणस्थानं किम्। दन्तः अस्ति। अस्तु दन्तः उच्चारणस्थानम् अस्ति। पुनश्च प्रयत्नम् इत्युक्ते आभ्यन्तरप्रयत्नः तत्र गृह्यते। आभ्यन्तरप्रयत्नः कः। स्पर्शानुभवति खलु। तर्हि स्पृष्टः प्रयत्नः अस्ति। अस्तु आभ्यन्तरप्रयत्नः। तर्हि दन्तस्थानं केषां भवति अन्येषां वदन्तु। आम् विकारस्यापि भवति तवर्गस्त पुनः थ द थ पुनः न ऋतु ल पुनः स दकारस्यापि भवति सकारस्यापि भवति। अस्तु पुनः स्पृष्टः प्रयत्नः स्पर्शानां भवति। स्पर्शानाम् इत्युक्ते कादयोमावसानां स्पर्शः इति अस्माभिः दृष्टः आसीत् खलु। अतः वर्गीयव्यञ्जनानि अत्र आगच्छन्ति। पुनः अत्र यदि दकारस्य सवर्णं पश्यामः चेत् एतेषु केवलं एते सन्ति खलु अनया रीत्या। स ल इत्यपि न आगच्छति खलु। कादयोमावसानां स्पर्शाः कादयोमावसानेषु प फ ब भ म इति तावद् आगच्छति खलु। शल ऊष्माणः ऊष्माणवर्णानां कश्चन प्रयत्नभेदः भवति खलु। एषद् विवृतम् ऊष्मणां विवृतं स्वराणाम् एवम् अस्माभिः पठितम्। अतः त थ द ध न एते सवर्णवर्णाः अत्र सन्ति। तर्हि सकारस्य अयं सकारः यद्यपि अस्य
इत्युक्ते अस्य स्थाने दकारस्य सवर्णः कश्चन भवितुम् अर्हति इति उक्तमस्ति। तर्हि कः सवर्णः भवतु इत्येतदर्थम् अस्माभिः स्थानप्रयत्नादिकं मेलनीयम् अनेन सह। तर्हि अत्र पश्यामः दन्तस्थानं तु सर्वेषाम् एव अस्ति। अस्तु, दन्तस्थानं यदि स्वीकुर्मः, इदानीं पश्यन्तु, आदेशः अस्य पूर्वसवर्णः करणीयः। इदानीं स्थानेन्तरतमः इति परिभाषायाः साकारं स्वीकुर्मः। तर्हि कः आदेशः अत्र पूर्वसवर्णत्वेन भवतु इत्येतदर्थम् अस्माभिः स्थानं मेलनीयं पूर्वम्। अस्तु, तर्हि स्थानमेलनं कुर्मः चेत् सवर्गस्य सम्पूर्णस्य स्थानं दन्तः अस्ति। अतः सर्वेषाम् अपि आदेशानां दन्तस्थानम् अस्ति। अतः स्थानमेलनेन कार्यं न चलति खलु। सर्वोऽपि सम्प्राप्तः, दकारः अपि प्राप्तः, थकारः अपि, दकारः अपि, धकारः अपि, नकारः अपि सम्प्राप्तः अस्ति। अस्तु, पुनः किम् अस्ति, आन्तरतम्यपरीक्षायै किं चतुष्टयं विचारयितुं शक्यते खलु। चत्वारः विचाराः तत्र क्रियन्ते स्थानेन्तरतमः इत्यत्र। कः विचारः क्रियते वदन्तु। अस्तु, तर्हि अर्थकृतं यदि कुर्मः चेत् अर्थेन अत्र कार्यं न चलति। यतोहि वर्णानाम् इत्युक्ते पृथक् पृथक् अर्थाः न भवन्ति प्रायः। अतः अर्थकृतं साम्यम् अपि अत्र न सम्भवति। यदि शब्दस्य शब्दः एव अर्थः स्वीक्रियते तदापि अत्र भेदः अस्ति सर्वेषाम्। अस्तु, तर्हि अर्थकृतसाम्येनापि कार्यं न चलति। पुनः प्रमाणकृतम् अस्ति। तर्हि यावान् प्रमाणकृतम् इत्यनेन किं गृह्यते तत्र इत्युक्ते, प्रमाणम् इत्युक्ते मात्रा अत्र गृह्यते शब्देषु। मात्रा गृह्यते खलु। तर्हि सकारस्य कति मात्रा अस्ति अत्र वदन्तु। अर्धमात्रा अस्ति। यतोहि व्यञ्जनं चार्धमात्रिकम् इति पङ्क्तिः अस्माभिः स्मर्यते। अतः सकारस्यापि अर्धमात्रा, पुनः एतेषां सर्वेषामपि अर्धैव मात्रा अस्ति। अतः स्थानेन कार्यं न चलितं, पुनः अर्थेन कार्यं न चलितं, पुनः प्रमाणेनापि कार्यं न चलितं। इतः परम् आगच्छति, एतदपि मार्जयामि, स्मरन्ति भवन्तः। इतः परम् आगच्छति गुणकृतम् आन्तर्यम्। अस्तु, गुणशब्देन अत्र किं गृह्यते, बाह्यप्रयत्नः गृह्यते। अतः इदानीं बाह्यप्रयत्नः मेलनीयः। एवं प्रकारेण पश्यन्तु, यद्यपि बाह्यप्रयत्नस्य सवर्णसंज्ञायाम् उपयोगः नास्ति, किन्तु यदा वयम् आन्तर्यमेलनम् इच्छामः तदानीं बाह्यप्रयत्नस्य उपयोगः अस्ति खलु। एतत् इत्युक्ते शास्त्रेषु अत्र सिद्धान्तकौमुद्याम् अपि पङ्क्तिः अस्ति, आन्तरतम्यपरीक्षायाम् उपयुक्ष्यन्त इति। एवं कृत्वा बाह्यप्रयत्नानां कृते पङ्क्तिः लिखिता वर्तते। अतः इदानीं बाह्यप्रयत्नः मेलनीयः अस्माभिः। इदानीम् एतेषु पश्यन्तु, त थ द ध न इति अस्ति खलु, पुनः स अस्ति। एतेषां बाह्यप्रयत्नः द्रष्टव्यः। पुनः स अस्ति, स इत्यस्य अत्र लेखिष्यते। इदानीं तकारस्य थकारस्य च बाह्यप्रयत्नः कः भवति। तकारस्य कः भवति वदन्तु। आम्, विवार श्वास अघोष। पुनः थकारस्यापि विवार श्वास अघोष, सम्यक् खलु। पुनः दकारस्य बाह्यप्रयत्नः कः वदन्तु। संवारः, नादः, पुनः घोषः। अस्तु, पुनः तथैव धकारस्य नकारस्य च संवार नाद घोष, नकारस्यापि संवार नाद घोष अस्ति।
पुनः सकारस्य बाह्यप्रयत्नः कः इति विचारणीयः। सकारस्य बाह्यप्रयत्नः कः? आम्, यतोहि खरु विवारः श्वासः घोषश्च इति पङ्क्तिः अस्ति खलु, अतः सकारस्य विवारः पुनः श्वासः अघोषश्च। अस्तु, तर्हि विवार श्वास अघोष प्रयत्नयुतम् अस्माकं दकारः नास्ति, धकारः नास्ति, नकारः नास्ति, अतः एतत् त्रयं तु आदेशः न भवितुम् अर्हत्येव। सम्यक् खलु? एते आदेशाः न भविष्यन्ति, किन्तु अत्र आदेशद्वयम् इतोपि सम्प्राप्तम्, तकारः थकारश्च। पुनः अस्माभिः किं मेलनीयम्? एकः इतोपि अंशः आसीत् बाह्यप्रयत्नेषु, एकः आम् अल्पप्राण महाप्राणः। तर्हि पश्यन्तु, तकारस्य अल्पप्राणत्वं भवति महाप्राणत्वं वा? आम्, एतद् अस्माभिः दृष्टमासीत् खलु, अस्य अल्पप्राणः महाप्राणः तथैव अग्रे अल्पप्राणः महाप्राणः। यद्यपि अनेन प्रयोजनं नास्ति इदानीम्, एतद् गतम्। अस्तु, अतः दधानः इति तु न भविष्यत्येव, यतोहि अयमेव न मिलितः। तर्हि अल्पप्राण महाप्राण विचारं कुर्मः चेत् तकारस्य अल्पप्राणः अस्ति, पुनः थकारस्य महाप्राणः अस्ति, पुनश्च सकारस्य अल्पप्राणत्वम् अस्ति महाप्राणत्वं वा? महाप्राणत्वम्, अल्पप्राणत्वं नास्ति, महाप्राणत्वं, महाप्राण अस्ति अयम्। अस्तु, सकारः महाप्राण अस्ति। अस्माभिः एतत् इत्युक्ते वर्गाणां प्रथम तृतीय पञ्चमः पुनः यणश्चाल्पप्राणाः इति अस्ति खलु, पुनः द्वितीय चतुर्थौ शलश्च महाप्राणाः अस्ति खलु। आम्, श श स ह इत्येतेषां महाप्राणः भवति, अतः स इति महाप्राणयुतः अस्ति। अतः विवार श्वास अघोष पुनः महाप्रयत्नः महाप्राणरूपः सकारः यः अस्ति, तस्य स्थाने तादृशः एव आदेशः भविष्यति यस्य विवार श्वास अघोष महाप्राणश्च प्रयत्नः भवेत्। तर्हि एतेषु तवर्गेषु मध्ये कस्य तादृशः अस्ति? थकारस्यैव अस्ति, अतः थकारः एव आदेशः भविष्यति सकारस्य स्थाने। अस्तु, एवं प्रकारेण अस्माभिः गुणकृत आन्तर्यमेलनेन अत्र आदेशस्य निश्चयः क्रियते। अतः सकारस्य स्थाने, एतत् स्पष्टं खलु? स्पष्टं? तर्हि सकारस्य स्थाने इदानीं कः पूर्वसवर्णः भविष्यति? थकारः। तर्हि सकारस्य स्थाने थकारः भविष्यति इति अस्माभिः केन सूत्रबलेन ज्ञातम्? उदस्थस्तम्भो इति तु वदति पूर्वसवर्णः, उदस्थस्तम्भो इति तु आगतः एव, किन्तु अनेन उदस्थस्तम्भोः इत्यनेन तु तवर्गः सम्पूर्णः अपि प्राप्तः खलु, यतोहि पूर्वसवर्णः उक्तः। तर्हि सवर्णसंज्ञा तु एतेषामपि अस्ति खलु, अनेन सह दकारेण सह, किन्तु पुनः थकारः एव आदेशः इति केन सूत्रेण ज्ञातम् अस्माभिः? नहीं, पुनः विचिन्त्य वदन्तु, आन्तर्यमेलनं केन सूत्रेण क्रियते? स्थानेन्तरतमः। तर्हि उदस्थस्तम्भोः पूर्वस्य इत्यनेन सवर्गः सम्पूर्णः अपि प्राप्तः, तर्हि अत्रापि अनियमत्वं भवति। इत्युक्ते सकारस्य स्थाने कः तवर्गः इति निश्चयः अस्माभिः न कर्तुं शक्यते। तर्हि स्थानेन्तरतमः अत्र आगच्छति, वदति स्थानकृतं गुणकृतं प्रमाणकृतं पुनः अर्थकृतं च आन्तर्यं मेलयित्वा भवान् आदेशस्य निश्चयं कर्तुं शक्नोति। अतः स्थानेन्तरतमः इति सूत्रसहकारेण पुनः तवर्गः आदेशः तु भवति, किन्तु थकारः एव आदेशः इति ज्ञातः अस्माभिः। अस्तु, तर्हि उदस्थस्तम्भो पूर्वस्य वदति, उदः शब्दाद्व्यवहितपरत्वविशिष्टस्य
स्था स्तंभ इत्यनयोः परत्वविशिष्टयोः स्था स्तंभ इत्यनयोः सकारस्य स्थाने थकारः आदेशः भवति। अस्तु, स्पष्टं खलु? स्पष्टमस्ति? अतः इदानीं थकारः आदेशः भविष्यति चेत् पश्यन्तु अत्र किं भविष्यति इदानीम्। अत्र उद पुनः स्थानम् इत्यत्र थकारः आदेशः जातः चेत् उद पुनः थ पुनः थानम्, सम्यक्? एतद् रूपं भवति। पुनः अत्र पश्यामः, उद पुनः थ पुनः तम्भनम्। अस्तु, एतद् रूपं भवति। अत्र पुनः एतत्तु जातम् उदस्थस्थस्य इत्यनेन एतावान् कार्यं कृतम्। अत्र इदानीम् अपरं सूत्रम् अत्र आगच्छति। प्रयोगं साधयितुम् अपरं सूत्रद्वयम् आयास्यति। अत्र एकम् अस्ति झरो झरि सवर्णे। एतत् सर्वमपि सूत्रं क्रमेणैव अस्माकम् आयास्यति। इदानीं झरो झरि सवर्णे इति सूत्रम् अस्ति। एतद् मार्जयामि वा इदानीं? तर्हि झरो झरि सवर्णे इति सूत्रम् आगच्छति। वदति हलः परस्य इत्युक्ते हल् भवतु अत्र, पुनः अत्र झर् भवतु, पुनः अत्र सवर्ण झर् भवतु। झर् प्रत्याहारः अस्ति, हल् अपि प्रत्याहारः अस्ति, अतः अयं सवर्णः अपेक्षितः। पुनः अयं यः झर् भवति तस्य अनेन लोपविधानं क्रियते, लोपः भवति। एतच्च वदति झरो झरि सवर्णे इति सूत्रम्। आयास्यति अग्रे तस्य विभक्त्यादिकं पदार्थविचारं करिष्यामः। तर्हि हलः परस्य इत्युक्ते हल् प्रत्याहारस्थवर्णानन्तरं यदि झर् प्रत्याहारस्थवर्णः अस्ति पुनश्च तस्मादपि परे सवर्ण झर् विद्यते चेत् अस्य लोपः विधीयते अनेन। किन्तु अयं च लोपः वैकल्पिकः भवति, विकल्पेन भवति। अतः एकस्मिन् पक्षे लोपः भवति, एकस्मिन् पक्षे च लोपः न भवति। अस्तु, तर्हि उदस्थानम् इत्यत्र पश्यामः। अयं दकारः हल् अस्ति खलु? हल् प्रत्याहारे दकारः आगच्छति, पुनः झर् प्रत्याहारे थकारः आगच्छति वा? थकारः आगच्छति, पुनश्च सवर्ण झर् थकारः अस्ति अत्र अस्ति। तर्हि अस्य लोपः भविष्यति विकल्पेन। अस्तु, तर्हि एकस्मिन् पक्षे तु एतदेव रूपं। पुनः यदा लोपः भवति, यदा लोपः अस्ति तदा उद् पुनः थ इत्यस्य लोपः भविष्यति। एतद् अवगच्छन्तु, अत्र थ न लिखामि, पुनः थानम् इति अवशिष्टम्। सम्यक् अस्ति। पुनः तथैव अत्रापि पश्यामः, उद् अस्ति, अयमपि हल् वर्णः। पुनः झर् प्रत्याहारे थकारः आगच्छति। झर् प्रत्याहारे के वर्णाः आगच्छन्ति? कश्चन स्वेच्छया वदतु एकवारं। झर् प्रत्याहारम् उच्चारयन्ति वा एकवारम्? एकैकशः वदन्तु। पश्यन्तु, अर्चना जी भवती वदतु। आम्। जब छठ स पर्यन्तमेव श श स। यतोहि झर् अस्ति खलु, श श सर्, हल् न अस्ति खलु? झर् अस्ति, अतः श श स। अस्तु, एते वर्णाः, अतः तत्र थकारोऽपि अस्ति।
तर्हि अत्रापि अयं हल् अस्ति, पुनः अयं झर्, पुनः तकारः सवर्णझर् अस्ति खलु। थकार तकारयोः सवर्णसंज्ञा अस्ति खलु। कथम् अस्य प्रयत्नं मेलयन्तु। थकारस्य उच्चारणस्थानं किम्? आम्, तर्हि थकारस्यापि दन्तः तकारस्यापि दन्तः, पुनः स्पृष्टं प्रयत्नं, द्वयोः अपि स्पृष्टं प्रयत्नम्, अतः सवर्णसंज्ञा अस्ति। तर्हि सवर्णः झर् परे अस्ति अत्रापि, तर्हि अस्य झरः विकल्पेन लोपः भविष्यति। तर्हि यस्मिन् पक्षे लोपः चेत् उद् पुनः तम्भनम्, तम्भनम्। अयं च विकल्पेन लोपः केन सूत्रेण कृतः? झरो झरि सवर्णे। आम्, झरि पुनः सवर्णे अस्ति। अस्य अयम् अर्थः कथम् आगतः इति वयं सूत्रार्थविचारक्रमे द्रक्ष्यामः। अस्तु, तर्हि झरो झरि सवर्णे इत्यनेन विकल्पेन लोपः कृतः। इदानीम् एकम् अपरमपि सूत्रम् अत्र आगच्छति। खरिच इति अस्माभिः पूर्वमपि चर्चितमस्ति। खरिच इति सूत्रं चर्चितं खलु। खरिच इति सूत्रं श्रुतमस्ति, अतः अत्र आगच्छति पुनः खरिच। खरिच खरिच इति वदति खर् प्रत्याहारस्थ वर्णे परे झलां चरः स्युः इति अस्माभिः पूर्वमपि दृष्टमस्ति। अत्र झल् भवतु, पुनः अत्र खर् भवतु, तर्हि अस्य झलः चर्तुं विधीयते। अस्तु, चर्तुं विधीयते। चर्तुम् इत्युक्ते वर्गाणां प्रथमाक्षरं सामान्येन। अस्तु, वर्गीयकार्यमस्ति चेत् वर्गाणां प्रथमाक्षरं क्रियते, तर्हि प्रथमाक्षरं क्रियते। अस्तु, तर्हि झल् अस्ति, ततः परं खर् प्रत्याहारस्थ वर्णः भवेत्। अत्र इदानीं पश्यन्तु, अत्र उद्थानम् एतदपि रूपम् अस्ति, पुनः एतदस्ति, एतद् रूपचतुष्टयम् अस्ति अस्माकं पार्श्वे। इदानीम् एकं, द्वितीयं च एतत्, एतस्यैव अंशः अयमस्ति। उद्थानं लोपानन्तरं पुनः एतस्यैव अयम् अंशः अस्ति, उद्तम्भनम् अस्ति खलु। तर्हि अत्र सर्वत्रापि वयं पश्यामः झल् प्रत्याहारे कः वर्णः आगच्छति? सामान्येन चतुर्थः, तृतीयः, द्वितीयः, प्रथमः, पुनः शकारत्रयम्, हकारश्च। अस्तु, सम्यक् खलु। झल् प्रत्याहारे इति आगच्छन्ति। पुनः चर् प्रत्याहारे के के आगच्छन्ति? च, ट, त, क, प, पुनः श, श, स आगच्छति खलु। तर्हि एते वर्गाणां प्रथमाक्षराणि सन्ति एतानि। च, ट, त, क, प। अस्तु, प्रथमवर्णः सन्ति खलु वर्गस्य। तर्हि अस्य झलां स्थाने चर्तुं विधीयते, किन्तु कदा? खर् प्रत्याहारस्थ वर्णः यदि परे अस्ति, तर्हि खर् प्रत्याहारे के वर्णाः आगच्छन्ति इति चेत् के आगच्छन्ति वदन्तु? ख, फ, छ, ठ, थ, वर्गस्य प्रथम द्वितीयाक्षरः, पुनः शकारत्रयम्। सम्यक् खलु। तर्हि हलः परस्य हल प्रत्याहारस्थ वर्णानन्तरं यदि खर् प्रत्याहारस्थ वर्णः अस्ति चेत् झलः स्थाने चर्तुं विधीयते। तर्हि अत्र पश्यामः, अत्र दकारः झल् प्रत्याहारे आगच्छति खलु। दकारः झल् प्रत्याहारे अस्ति। इदानीम् अस्तु, एतद् मार्जयामि। इदानीं भवन्तः अवगच्छन्ति एव। एतद् मार्जयामि। इदानीं झल् प्रत्याहारे दकारः आगच्छति। पुनः अत्र पश्यन्तु, थकारः खर् प्रत्याहारे आगच्छति खलु।
वर्गस्य द्वितीयाक्षरमस्ति, अतः खल् प्रत्याहारे आगच्छति। अतः अस्य दकारस्य चर्तुं विधीयते केन सूत्रेण? खरिच इति सूत्रेण। अतः चर्तुं विधीयते चेत् दकारस्य स्थाने कः आदेशः? तकारः। तर्हि एतदपि मार्जयामि इदानीं। तकारः, तर्हि तकारः क्रियते चेत् खरिच उद् खरिच इति सूत्रम् अत्र कुर्वन्तु। अत्र भवति उद् नहीं तकारः जातः, उत् पुनः थ थानम्। अस्तु, मेलयामश्चेत् उत्थानम् एवं लेखितुं शक्यते। उत्थानम् एतद् रूपं निष्पद्यते। अस्तु, पुनः उद्थानम् इत्यत्रापि तथैव दकारः झल् अस्ति खलु, झल् प्रत्याहारे अस्ति, नहीं झल् प्रत्याहारे अस्ति खलु दकारः, तर्हि थकारः पुनः खर् प्रत्याहारे आगच्छति। अतः खरि परे झलस्य चर्तुं विधीयते। तर्हि द्वितीयस्य एतत् प्रथमस्य अस्ति, पुनः प्रथमस्य द्वितीयांशः यः अस्ति, अत्र तकारविधानं क्रियते। उद् दकारस्य स्थाने तकारः, पुनः थानं क्रियते खलु, उत्थानं। पुनः एतत् मेलयामः, इत्युक्ते हलन्तं न लिखामः चेत् अर्धतकारः अत्र लिख्यते, उत्थानम् इति रूपं भवति खलु, स्पष्टं? तर्हि यदा लोपः भवति झरुझरि सवर्णे इत्युक्ते झरुझरि सवर्णे इत्यनेन यदा लोपः भवति तदा उत्थानम् इति रूपं खरिच इति सूत्रसहकारेण। पुनः यदा लोपः न भवति तदा उत्थानम् उत्थानम् एवं। पुनः पश्यन्तु, उद्थम्भनम् इत्यत्रापि तथैव खरिच इत्यनेन दकारस्य स्थाने यदा तकारः क्रियते तर्हि उद् अयं द्वितीयस्य रूपं, दकारस्य स्थाने तकारः कृतः, उत् पुनः थ तम्भनम्। अस्तु, तर्हि एतत् मेलयामश्चेत् त थ एवं लिखितुं शक्यते, त थ एवं। पुनः एतदपि मेलयामश्चेत् थकारः अपि अधः लेखितुं शक्यते। अतः एतत् मेलित्वा लिखामि किञ्चित्, उत्थतम्भनम्, तकारः पुनः थकारः। अस्तु, उत्तम्भनम् एतत् रूपं भवति यदा लोपः न भवति तदा। किन्तु यदा लोपः भवति तदा किं रूपं? तदा एतद् रूपं भवति, उद् पुनः तम्भनम् अस्ति दकारस्य स्थाने। इदानीमपि पश्यन्तु, तकारः खल् प्रत्याहारे आगच्छति खलु, तकारः यतोहि प्रथम-द्वितीयाक्षरम् आगच्छति, अतः तकारः अपि खल् प्रत्याहारे अस्ति, पुनः दकारः झल् प्रत्याहारे अस्ति। अतः अस्य चर्तुं विधीयते चेत् दकारस्य स्थाने तकारः, उत् पुनः तम्भनम्। एवं द्वयं रूपं निष्पद्यते। अस्तु, सम्यक् खलु? एतत् इदानीं यद्यत् सूत्रम् इदानीम् उक्तं, झरुझरि सवर्णे पुनः खरिच पुनः तस्मात् इत्युत्तरस्य आदेशपरस्य इत्येतेषाम् अर्थविचारं वयम् एकैकशः करिष्यामः। पुनः एतत् पश्यन्तु, इदानीं किञ्चित् दृष्टिम् अत्र स्वीकुर्मः। खरिच इत्यस्य सूत्रस्य उदाहरणरूपेण एतद्द्वयं दर्शितम् अस्ति। एतद्द्वयं न दर्शितं, किन्तु एतदपि रूपं भवति इति अवगन्तव्यम्। खरिच इत्यस्य उदाहरणे एतदर्थं दत्तं, यतोहि झरुझरि सवर्णे इति सूत्रस्य प्रवृत्त्यनन्तरम् अपि रूपनिष्पत्तिः न भवति, अपि तु खरिच इति सूत्रस्य प्रवृत्त्यनन्तरम् एव रूपस्य निष्पत्तिः भवति, पदनिर्माणं भवति, शब्दनिर्माणं भवति। अतः तत्रैव उदाहरणमिदं दत्तमस्ति। अस्तु, तर्हि अद्य अस्माकं समयः प्रायः समाप्तः अस्ति। श्वः एकैकशः सूत्राणाम् अर्थविचारः करिष्यते। अत्रैव कक्षां विरमामः। इदानीम् तर्हि परस्परं मेलिष्यामः।
आम् परश्वः मेलिष्यामः। तर्हि इदानीं प्रश्नः श्वः आम् परिचयसत्रम् अस्ति। कदा कुर्मः वदन्तु? आम् अस्तु, 2 सौकर्यमस्ति वा सर्वेषां? 2 कथं भविष्यति? आम् 2 कुर्मः वा? आम् सर्वेषां रिक्तता भवति प्रायः। अस्तु तर्हि 2 वयं मेलिष्यामः श्वः परिचयसत्राय। श्वः कक्षा न भविष्यति। इदानीं प्रश्नाः सन्ति चेत् आम् परिचयवर्गः अस्ति। अस्तु, चिरप्रतीक्षितः परिचयवर्गः सत्यं खलु? तर्हि इदानीं प्रश्नाः सन्ति चेत् पृच्छन्तु। आम् किमिति?